श्रीमहामृत्युञ्जय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्रित्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाल अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुवारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्योजानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्री शिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भो सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायादघोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणम् दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन्मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यः चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री आदित्यकवचम् ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदेच्छन्दसि गृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे पाठे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरे सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा हृणिः पातु शिरोदेशं सूर्यफालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगत्पते आयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः
तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात् श्रीपितृस्तोत्रम् अर्चितानाममूर्तानां पितॄणां दीप्ततेजसाम् नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युपददावपि नक्षत्राणां ग्रहाणां च वायग्न्योर्नवसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिण्यश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्रित्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाल अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुवारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्योजानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौमे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भो सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायादघोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः
सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन्मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यः चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदे छन्दसि गृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे पाठे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वारखिल्यादिभिर्वृतम् देवासुरे सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यफालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगत्पते आयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितॄनप्युपददावपि नक्षत्राणां ग्रहाणां च वायग्न्यो नवसस्तथा द्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः प्रजापतेः कष्पाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः
नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिण्यश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्रित्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुरुवारुकमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्योजानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भो सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायादघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदम् सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन्मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यः चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्री आदित्य कवचम् ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदेच्छन्दसि गृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे पाठे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वारखिल्यादिभिर्वृतम् देवासुरे सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा हृणिः पातु शिरोदेशं सूर्यफालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्
मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगत्पते आयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितॄनप्युपददावपि नक्षत्राणां ग्रहाणां च वायग्न्यो नवसस्तथा द्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तेधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिण्यश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्रित्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाल अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुवारुकमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्योजानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः।
प्रसौमे श्री शिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भो सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पायादघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन्मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यः चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारे भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुभ जगदे छन्दसि गृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे पाठे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरे सदा वन्द्यं ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यफालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगत्पते आयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तम दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा
सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्यचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युपददावपि नक्षत्राणां ग्रहाणां च वायग्न्योर्नवसस्तथा द्यावा पृथिव्योऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातॄन्नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तेधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिण्यश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः।